अथ कल्किस्तोत्रम् सुशान्तोवाच जय हरे मराधीशसेवितं तव पदाम्बुजं भूरिभूषणं कुरु ममाग्रत दुसत्कृतं त्यजमहामते मोहमनात्मना तव वपुर्जग्रुपसम्पदा विरचितं सता मानसे स्थितम् रतिपतेर्मनो मोहदायकं कुरुविचेष्टितं कामलं तवयसो तव यशो जगच्छोकनाशनं मृदुकथामृतं प्रीतिदायकम् स्मितसुधोक्षितं चन्द्रवन्मुखं तव करोत्पलं लोकमङ्गलम् मम पतिस्त्वयं सर्वदुर्जयो यदि तवा प्रियं कर्मणाचरेत् जहि तदात्मना शत्रुमुद्यतम् कुरु कृपां न चेदिदृगीश्वर महदहं युतं पञ्चमात्रया प्रकृतिजायया निर्मितं वपु तव निरीक्षणात् तद्लीलाजग स्थितिलयोदयं ब्रह्मकल्पितम् भुवि यन्मरु द्वारितेजसां राशिभि शरीरेन्द्रियाश्रितै त्रिगुणया स्वया मायया विभो कुरु कृपां भव सेवनार्थिनां तव गुणालयं नाम पावनं कलिमलापः कीर्तयन्ति ये तव भा तापतापिता मुहुरहो जना संसरन्ति नो तव जनुर्सतां मानवर्धनं जिनकुलक्षयं देवपालकम् कृतयुगार्पकं धर्मपूरकं कलिकुलान्तकं संतनो मे मम गृहं पते पूतनतृकं गजरथेर्ध्वजे चामरेर्धने मणिवरासनन् सत्कृतिं विना तव पदाब्जयो शोभयन्ति किं तव जगद्वपु सुन्दरास्मितं मुखमनिन्दितं सुन्दरारवम् यदि न मे प्रियं वल्गुचेष्टितं परिकरोत्यहो मृत्युरस्विह हयचरभयहरकरहरशरणं खरतरवरशर दशबलदलनम् जय हत पर भर भवभरनाशन श्वसधर शतसमर सभरदमन ॐ इति श्रीकल्किपुराणे सुशान्तकृतं कल्किस्तोत्रं सम्पूर्णम्